आरम्भं तेनाक्षरक्षमाम्नाय मदिगम्यं महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्ते परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। अस्तु। इदानीं वयम् आरम्भं कुर्मः। अस्माकं विषयः वयं ह्यः कियत्पर्यन्तं दृष्टवन्तः। अन्तिकबाठयोर्नेदसाधोः इति तावत्पर्यन्तं वयं दृष्टवन्तः। इदानीम् अग्रिमसूत्रं किञ्चित् दीर्घं सूत्रमस्ति। स्थूल दूर युव ह्रस्व क्षिप्र क्षुद्राणां यणादिपरं पूर्वस्य च गुणः इति अग्रिमं सूत्रम्। स्थूल दूर युव ह्रस्व क्षिप्र क्षुद्राणाम् एतेषां शब्दानां यणादिपरं पूर्वस्य च गुणः इति उक्तम्। यणादिपरं लोपः इति अनुवर्तते। लोपः इति तत्र अनुवर्तते। इष्टमेयस्सु इति अनुवर्तते। इष्टमेयस्सु इति अनुवर्तते, लोपः इति अनुवर्तते। यदा तत्र एकं स्वीकृत्य तत् कथं किं तत्र का प्रक्रिया भवति इति वदामि। स्थूल इति शब्दः तत्र यणादिपरं लुप्यते। इष्टमेयस्सु इति भवन्तः जानन्ति। इष्टन इयसुन्न इमनिच् एते प्रत्ययाः इष्टमेयाः इति। एतेषु प्रत्ययेषु परेषु इत्यर्थः। प्रातिपदिकस्य यणादिपरं लुप्यते। यणादिपरं लुप्यते इत्युक्ते यण् प्रत्याहारस्य यः वर्णः तद् अनन्तरं तस्य परं यदस्ति तद् लुप्यते इत्यर्थः। यदा उदाहरणाय स्थूल इति शब्दः। स्थूल इति शब्दे ल इति यण् अस्ति, तर्हि लकारस्य लोपः भवति। यण् आदि इति उक्तं। यण् आदि अर्थात् यण् अनन्तरं तस्य अनन्तरं ये शब्दाः वर्णाः भवन्ति ते इत्युक्ते ल अपि भवति, तदुत्तर अकारस्यापि लोपः भवति। तदेव यणादिपरं लुप्यते इति एतस्य सूत्रस्य एकविधिः। अर्थात् स्थूल दूर, दूर मध्ये र अस्ति, युवा मध्ये व अस्ति, ह्रस्व मध्ये व अस्ति, क्षिप्र मध्ये र अस्ति, क्षुद्र मध्ये र अस्ति। अर्थात् एते सर्वे यण् अस्ति। तर्हि यणादिपरं लुप्यते इति एकः नियमः। पूर्वस्य च गुणः। पूर्वस्य च गुणः इत्युक्ते अवशिष्यते यत् यदा स्थूल इत्यत्र ल इति लुप्तः, अवशिष्यते किं? स्थू इति अस्ति। तर्हि तत्र ओकारस्य उकारस्य गुणः भवति। यदा दूर, दूर इत्यत्र र लुप्यते, ततः पूर्वं पुनः किमस्ति? पूर्वं किमस्ति? उ अस्ति, तस्य ऊकारस्य गुणः भवति। एवं सर्वत्र भवति। यत्र गुणः भवितुम् अर्हति तत्र भवति, यत्र गुणस्य स्वरूपं नास्ति। क्षिप्र इत्यत्र भवति, क्षुद्र इत्यत्र भवति, ह्रस्व इत्यत्र भवति, ह्रा भवति। तर्हि एवं सर्वत्र एवं नियमः। तदेव वस्तुतः एतस्य सूत्रस्य कार्यम्। इदानीं वयं सूत्रं पश्यामः। स्थूल दूर युव ह्रस्व क्षिप्र क्षुद्र एते इत्येतेषाम् इत्यर्थः। क्षुद्राणाम् इत्युक्ते एते इत्येतेषां। यण आदिः यस्य इति यणादि। परमिति यणादि इत्यस्य विशेषणं। परमिति यणादि इत्यस्य विशेषणं। परभूतं यणादि इत्यर्थः। परभूतं यणादि, यण तदनन्तरं यदस्ति तत् परभूतं यणादि इत्यर्थः। तदनन्तरं मनोरमायाम् अस्ति सर्वं। परमिति यणादि इत्यस्य परभूतं यणादि इति लुप्यते। अल्लोपो अनः इति सूत्रात्
अनुवृत्तं लोपपदम् इह कर्मणि खञन्तम् आश्रियते। अस्तु, लोपः इति प्रयोगः कृतः। तर्हि सूत्रार्थः कः अस्ति? सूत्रार्थः येषाम् इत्युक्ते स्थूल दूर युव ह्रस्व क्षिप्र क्षुद्राणां यणादिपरं लुप्यते। यणादिपरं लुप्यते इति अहं दर्शितवान्। इदानीं कथं लुप्यते इति। यदा स्थूल इत्यस्य यण ल तस्य तद् अनन्तरं यण आदि अर्थात् ल अपि लुप्यते, तदुत्तर अकारोऽपि लुप्यते, र लुप्यते, तदुत्तर अकारोऽपि लुप्यते, युवन् इत्यत्र वकारः वन् इति भागः लुप्यते, ह्रस्व इत्यत्र व लुप्यते, क्षिप्र इत्यत्र र लुप्यते, क्षुद्र इत्यत्र इति एवं नियमः भवति। तर्हि तत्र अनन्तरम् अपरमपि अस्ति। येषां यणादिपरं लुप्यते पूर्वस्य च गुणः। पूर्वस्य अवशिष्टः यः वर्णः पूर्वभागः भवति तस्य तु किं भवति? तस्य गुणः भवति इत्यर्थः। इत्युक्ते स्थू इति यदस्ति तद् स्थो भवति इत्यर्थः। एतावदस्ति तस्य विवरणमस्ति। तर्हि सूत्रार्थः स्पष्टः। येषां शब्दानां यणादिपरं लुप्यते पूर्वस्य च गुणः स्यात्। पूर्वस्य च गुणः इष्ठादिषु इत्यर्थः। इष्ठादिषु इत्यर्थः। तर्हि तत्र किमस्ति? स्थविष्ठः, दविष्ठः, यविष्ठः इत्यादि रूपाणि भवन्ति। एकैकं रूपं वयं पश्यामः। स्थविष्ठः, स्थविष्ठः अथवा स्थवीयान् इति रूपद्वयं भवति। इयसुन् भवति चेत् स्थवीयान् इति। द्वयोः मध्ये एकस्य करोति, अर्थात् अतिशयत्वं दर्शयति चेत् स्थवीयान् इत्यादि रूपाणि भवन्ति। तत्र स्थूलशब्दात् तर्हि तत्र येषु आवयोः वा अतिशयेन स्थूलः इति। येषु आवयोः वा अतिशयेन स्थूलः अर्थात् अत्यन्तं स्थूलः इत्यर्थे स्थविष्ठः इति शब्दः। स्थविष्ठः मूलशब्दः स्थूल इति प्रातिपदिकम्। स्थूल इति प्रातिपदिकात् इष्ठन्, इष्ठ इति प्रत्ययः, इष्ठ इति प्रत्ययः। तर्हि स्थूल इष्ठ इति भवति। अनेन सूत्रेण विषयद्वयं यणादि लोपः लकारोत्तर अनन्तरं स्थू इत्यस्य गुणः। तर्हि स्थो इष्ठ इति भवति। स्थो इष्ठ इति भवति। स्थो इष्ठ इति भवति। स्थो इष्ठ इति स्थिते तत्र ओकारः तस्य अवादेशः भवति। स्थो इष्ठ इति अवादेशे स्थविष्ठ इति रूपं भवति। स्थविष्ठ इति एकं रूपम्। इयसुन् प्रत्ययः भवति चेत् स्थवीयान् इति रूपं भवति। प्रक्रिया तु समानः। अतिशयेन दूरः इत्यर्थे दविष्ठः इति शब्दः। अतिशयेन दूरः इति दविष्ठः। दूरशब्दः, दूरशब्दात् इष्ठन् प्रत्ययः। दूर इष्ठ। अत्रापि यणादि लोपः। तर्हि दू इति अवशिष्यते। दू इष्ठ। उकारस्य स्थाने गुणः दो इष्ठ। अवादेशे दविष्ठ इति रूपं भवति। दविष्ठः। दूर इष्ठ यणादि लोपः। तर्हि दू इष्ठ गुणे दो इष्ठ अवादेशे दविष्ठ। सुप्रत्यय विसर्गे दविष्ठ। एवं यविष्ठः इति शब्दः। यविष्ठः इत्युक्ते
युवन् शब्दः एषु अनयोः वा अतिशयेन युवा इति विग्रहवाक्यम्। एषु अनयोः वा अतिशयेन युवा इत्यर्थे अतिशयेन युवा इत्यर्थे तत्र युवन् इति शब्दः युवन् शब्दाद् अन् इत्यस्य लोपः भवति अवन् इत्यस्य यु इति अवशिष्यते यु इष्ट गुणः यो इष्ट अवादेशः यविष्ठ इति रूपं भवति। ह्रसिष्ठः इति रूपं ह्रसिष्ठः अतिशयेन ह्रस्वः एषु अनयोः वा अतिशयेन ह्रस्वः इत्यर्थः। तस्मिन् अर्थे ह्रस्वशब्दः इष्टन् ह्र इति भवति खलु ह्र इत्यस्य लोपे ह्र इति भवति तत्र ह्रस्व शब्दः क्षिप्र शब्दः ह्रस्व क्षिप्र क्षुद्र तत्र इमनिच् प्रत्ययः अपि भवति। ह्रसिष्ठः इति रूपं भवति ह्रस्व वकार उत्तर एतस्य लोपः भवति तर्हि ह्रस् अत्र गुणस्य स्कोप् नास्ति अत्र गुणः न भवति कारणं ह्रस् इति अस्ति खलु ह्रसि इति अस्ति तत्र ह्रस् इष्ट ह्रसिष्ठ गुणः तु नास्ति तत्र किमर्थं तत्र गुणार्थं युक्तवर्णः स्वरः नास्ति तत्र ह्रस् इति अस्ति ह्रस् इति सकारः अस्ति सकारः अस्ति इति तत्र गुणः न भवति ह्रसिष्ठ क्षेपिष्ठ क्षिप क्षेपिष्ट क्षेपधातु क्षिप्र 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 इत्यस्य क्षिप् इति अवशिष्यते अत्रापि गुणः नास्ति। अत्र क्षिप धातु अस्ति तत्र क्षिप इति अस्ति क्षिप्र इत्यत्र क्षिप्र क्षिप क्षिप्र इति भवति खलु रेफस्य लोपः भवति क्षिप इति भवति तत्र क्षिप इत्यत्र क्षि इत्यस्य गुणः भवति क्षेप इकारस्य गुणः भवति क्षेपिष्ठ इति रूपं भवति। क्षुद्रशब्दः क्षुद्रशब्दस्य अपि एवमेवं भवति क्षुद इति भवति क्षोद इति भवति क्षोदिष्ठ इति भवति एवं इयस् इयसुन् प्रत्ययः भवति। तत्र त्रिषु त्रयः शब्दाः ह्रस्व क्षिप्र क्षुद्र इति त्रयः शब्दाः तत्र कस्मिन् गणे भवति प्रध्वादिगणे अपि भवति। प्रध्वादिगणे अंतर्गत शब्दाः इति कृत्वा तेभ्यः शब्देभ्यः इमनिच् इति प्रत्ययः अपि भवति। प्रध्वादिगण पठितशब्देभ्यः तत्र एतद् भवति इत्युक्ते 5:1:21 इति सूत्रं पश्यतु प्रध्वादिगणः तत्र किं भवति इमनिच् प्रत्ययः विधीयते तर्हि तत्र एते त्रयः शब्दाः तत्रापि अन्तर्भवन्ति तेन कारणेन त्रिभ्यः शब्देभ्यः इमनिच् प्रत्ययः भूत्वा ह्रसिमा क्षेपिमा क्षोदिमा इति रूपत्रयमपि भवति। इमनिच् भवति चेत् इमन् इति भवति ह्रसिमन् क्षेपिमन् क्षोदिमन् तस्य प्रथमा एकवचने ह्रसिमा क्षेपिमा क्षोदिमा इति रूपाणि भवन्ति।
अग्रिमं सूत्रं तदपि दीर्घं सूत्रमस्ति। वस्तुतः सरलं सूत्रं केवलं दीर्घता दृश्यते। प्रिय स्फिर स्थिर स्फिर ऊरु बहुल गुरु वृद्ध तृप्र दीर्घ वृन्दारकाणां प्र स्फ प्रस्थ स्फ वम् इति किमस्ति? प्रस्थ स्फ वर वर इति अस्ति। वर बर्हि इति अस्ति तत्र। वर बंहि बंहि गर वर्षि त्रप द्राधि वृन्त इति तस्य पदं। प्रियस्थिरस्फिरोरुर्बहुल गुरुवृद्ध तृप्र दीर्घ वृन्दारकाणां प्रस्थस्फ वंबर्हि वंबर्हि गर्व गर्वर्त्रि गर्वर्षित्रद्राधिवृन्ताः इति द्राधिवृन्ताः इति। वर्षित्रद्राधि वर्षित्रद्राधिवृन्ताः वर्षित्रद्राधिवृन्ताः इति तत्र सन्ति। वर्षित्रद्राधिवृन्ताः प्रस्थवर्बंहि गर्वर्षि गर्वर्षि त्रद्राधिवृन्ताः इति। प्रस्थ स्फ वर बंहि गर वर्षि त्रप द्राधि वृन्द एते 10 आदेशाः भवन्ति। प्रासंगिकं सूत्रं षष्ठाध्यायस्य चतुर्थपादस्य सूत्रमस्ति। एतत् षष्ठाध्यायस्य चतुर्थपादस्य सूत्रमेतत्। तत्र प्रासंगिकं सूत्रं तत्र अनुवृत्तिः अस्ति। तत्र इष्टमेयस्सु परेषु अयं नियमः अपि एवमेव। तत्र इष्टमेयस्सु इति परे भस्य अङ्गस्य इति अधिकारः। तत्र एतेभ्यः शब्देभ्यः केभ्यः? प्रिय स्थिर स्फिर ऊरु बहुल गुरु वृद्ध तृप्र दीर्घ वृन्दारकाणाम् एतेभ्यः शब्देभ्यः एतेषां शब्दानाम् उपरि उक्त आदेशाः भवन्ति। प्रियादीनां क्रमात् प्रादयः स्युः। सूत्रार्थः स्पष्टः। प्रियादीनां शब्दानां स्थाने क्रमशः एते प्रादयः आदेशाः स्युः। कदा? इष्टादिषु परेषु। इष्टादिषु परेषु इष्टन इयसुन इमनिच्छ इत्यादिषु परेषु किं भवति? प्रियादीनां प्रिय इत्यस्य स्थाने प्र इति आदेशः भवति। स्थिर इत्यस्य स्थाने स्थ इति आदेशः भवति। स्फिर इत्यस्य स्थाने स्फ एवं क्रमशः द्रष्टव्यः। तावदेव सूत्रार्थः अस्ति। तेन कारणेन सूत्रे अधिकविवरणं करणीयं नास्ति। उदाहरणं पश्यामः। प्रियशब्दः प्रियादीनां प्रियान प्रेष्ठः स्थेष्ठः स्फेष्ठः एवं रूपाणि भवन्ति। प्रेष्ठ प्रेष्ठ इत्यस्य किं भवति? प्रियशब्दात् इष्ठन् प्रत्ययः प्रकृतेः प्रादेशः। अतिशयेन प्रियः इत्यर्थे प्रेष्ठः। अतिशयेन प्रियः इत्यर्थे प्रेष्ठः। तर्हि प्र इति भवति। प्रिय इत्यस्य स्थाने प्र इति आदेशः भवति। प्र इष्ठ प्रेष्ठ प्र इष्ठ प्रेष्ठ गुणः भवति खलु। प्र इष्ठ प्रेष्ठ इति गुणः भवति। तत्र टिलोपः न भवति प्रकृते गाच्। एवं द्वितीयः शब्दः कः अस्ति?
स्थेष्ठः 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 इत्यत्र किं भवति? स्थिरशब्दः, अतिशयेन स्थिरः, अतिशयेन स्थिरः। अतिशयेन स्थिरः इत्यर्थे अतिशयेन स्थिरः इत्यर्थे स्थेष्ठः इति रूपम्। एवमेव अन्यशब्दाः द्रष्टव्याः। केवलं विग्रहवाक्यं वदामि। अतिशयेन स्फिरः, स्फिरः इति अधिकः इत्यर्थः। स्फिरशब्दस्य अधिकः इत्यर्थः। वरिष्ठः, वरिष्ठः इति अग्रिमं रूपम्। अतिशयेन उरुः, अधिकः, अतिशयेन उरुः, उरुः इति श्रेष्ठः इत्यर्थः। अतिशयेन उरुः, अतिशयेन श्रेष्ठः इत्यर्थः। तर्हि उरु इति शब्दात् उरु इति शब्दस्य स्थाने कः आदेशः भवति? वर इति आदेशः भवति। वर, इष्ठ, वरिष्ठ। अतिशयेन बहुल, अतिशयेन बहुलः इत्यर्थे बहुलशब्दस्य स्थाने बंहि इति आदेशः भवति। तर्हि कथं भवति? बंहिष्ठः इति रूपं भवति। एवमेव त्रपिष्ठः भवन्तः द्रष्टुं शक्नुवन्ति अग्रे। एतत् एकैकं तत्र वक्तव्यं नास्ति। समाननियमः वृन्दारकशब्दः वृन्द इति आदेशः भवति। तावदेव। एवं दीर्घशब्दस्य द्राध आदेशः भवति, त्रप आदेशः भवति। एवं एवं इयसुन् प्रत्ययः भवति। इयसुन् प्रत्ययः भवति चेदपि एवमेवं भवति। तत्र स्थेयान् इत्यादि रूपाणि भवन्ति। यदा उदाहरणं स्था धातु, तत्र स्थिर इति शब्दात् अस्ति चेत् स्थ या इयसुन्, इयसुन् स्थेयान् इति रूपं भवति। स्फेयान् इति रूपं भवति। वरीयान् इति रूपं भवति। एवम् अन्यशब्दाः द्रष्टव्याः। बंहीयान्, गरीयान् इत्यादि रूपाणि भवन्ति। प्रिय, उरु, बहुल, गुरु दीर्घादीनां प्रध्वादित्वात् एते शब्दाः प्रध्वादिगणे अपि अन्तर्गताः सन्ति। के शब्दाः? प्रिय, उरु, बहुल, गुरु, दीर्घ। एतेषां शब्दानां प्रध्वादिगणत्वात् इमनिच् प्रत्ययः अपि भवति। तथा इमनिच् प्रत्ययः अपि भवति। प्रिय, उरु, बहुल, गुरु, दीर्घ एतेभ्यः। तर्हि इमनिच् प्रत्ययः अपि भवति चेत् यदा प्रेमा इति रूपं भवति। प्रेमा इति एकं रूपं भवति। तेभ्यः एवं के शब्दाः सन्ति? प्रियशब्दः अस्ति उरु, वरिमा इति रूपं भवति। उरु इति शब्दस्य इमनिच् प्रत्यये वरिमा, बंहिमा, बहुलम् इत्यस्य बंहिमा इमनिच्, गुरु, गरिमा प्रसिद्धः शब्दः। गरिमा इति शब्दः बहु प्रसिद्धः शब्दः अस्ति। गरिमा। दीर्घशब्दः, दीर्घशब्दः भवति चेत् दाधिमा इति भवति। द्राधिमा,
द्राधिमा इति शब्दः भवति। दीर्घशब्दस्य द्राधि इति तत्र आदेशः, द्राधिमा इति भवति। तत् केवलं विशेषः प्रिय, उरु, बहुल, गुरु, दीर्घ एतेषां शब्दानां प्रध्वादित्वात् किं भवति, प्रेम इत्यादि रूपाणि भवन्ति। इत्युक्ते इमनिच् प्रत्ययः भवति इत्यर्थः। इमनिच् प्रत्ययः भवति। अग्रिमं सूत्रम्। मम गृहे विद्युत् नास्ति, मम इन्वर्टर् अपि रात्रौ समाप्तम्। अहं न जानामि कियत् पर्यन्तम् अस्माकं वर्गः भवति इति। यदा मम लैपटॉप समाप्तं भवति चार्ज्, तदा वर्गः समाप्तः भवति। इदानीम् अहं पश्यन् अस्मि, अस्ति 49 मिनिट्स् इति दर्शयति, परन्तु तत् शीघ्रं शीघ्रं भवति, तत्र ग्राफिक्स् भवति खलु। अस्तु, बहोर्लोपः भूच बहोः इति अग्रिमं सूत्रम्। बहोः लोपः भूच बहोः इति अग्रिमं सूत्रम्। बहोः लोपः भू च बहोः इति पदच्छेदः। इष्टमेयस्सु इति तत्र अनुवर्तते। फस्य अङ्कस्य षष्ठाध्यायस्य सूत्रमस्ति एतत्। षष्ठाध्यायस्य चतुर्थपादस्य सूत्रमस्ति। प्रसङ्गवशात् अत्र आगतमस्ति प्रासङ्गिकं सूत्रम्। सूत्रार्थः बहोः परयोः इमेयसोः लोपः स्यात् बहोश्च भूरादेशः। अत्र विषयद्वयम्। बहुशब्दः, बहुशब्दात् परयोः इमेयसोः, इमेयसोः इत्युक्ते एते एव इष्टमेयसु, इष्टन्, इमनिच्, ईयसुन् एतेषां प्रत्ययानां लोपः भवति। बहोः इति बहुशब्दस्य स्थाने भू इति आदेशः अपि भवति। भू इति आदेशः भवति। बहोः परयोः इमेयसोः लोपः। आदेः परस्य इति नियमानुसारम् इमेयसोः इति लोपः इमा, इमेय, इमनिच् इत्यादि पूर्ण प्रत्ययानां लोपः न भवति। आदेः परस्य इति नियमानुसारं प्रत्ययस्य आद्यवर्णस्य लोपः भवति। आदेः परस्य इति परिभाषासूत्रं तत्र अस्ति। तस्य आधारेण पश्यतु, आदेः परस्य इति प्रत्यययोः आदिलोपः भवति इति तत्र नियमः। परस्य विधि यदि भवति तर्हि आदेः परस्य इति नियमः तत्र अस्ति। परिभाषासूत्रम् आदेः परस्य। तस्य नियमानुसारम् एतेषां प्रत्ययानां प्रथमवर्णस्य लोपः भवति। इ इत्यस्य लोपः भवति। इमनिच्, इष्ठन्, ईयसुन् इ इत्यस्य लोपः भवति। बहु इत्यस्य किं भवति? भू इति आदेशः भवति। तर्हि पश्यतु, भूमा, भूयान् इति रूपं भवति। सूत्रार्थः तु कौमुद्यामेव अस्ति। बहोः परयोः इमेयसोः, इमेयसोः, इमेयसोः इत्युक्ते एते सर्वे इष्ठन्, इमनिच्, ईयसुन् इति एतेषां लोपः एवं ग्रहीतव्यः। आदेः परस्य इत्यधिकारेण इति परिभाषया प्रथमवर्णस्य लोपः भवति इति स्वीकर्तव्यम्। बहुशब्दस्य स्थाने भू आदेशः च भवति। अयम् अनयोः वा अतिशयेन बहुः। ईयसुन् तु द्वयोः विषये एव भवति। इष्टं तु बहूनां विषये भवति। बहुभ्यः एकस्य विशेषतां दर्शयति चेत्
इष्ठन् द्वयोर्मध्ये एकस्य करोति चेत् इयसुन् एतदपि वयं सर्वदा स्मरामः अयम् अनयोः वा अतिशयेन बहु इत्यर्थे सबसे ज्यादा इत्यर्थे किं भवति बहुशब्दात् इमनिच् प्रत्ययः वा भवतु इष्ठन् प्रत्ययः भवतु प्रथमम् इमनिच् प्रत्ययस्य अस्ति भूमा भूमा इति अस्ति इमनिच् बहुशब्दः बहुशब्दात् एकनिमेषः तर्हि विद्युत् आगतः फैन् ऑन् कृतवान् अस्तु तत्र भू आदेशः भवति बहु इत्यस्य स्थाने भू इत्यस्य बहु इति बहु इत्यस्य स्थाने भू इति आदेशः भवति तर्हि कथं भवति रूपं भू इमनिच् इमन् इमन् इत्यस्य इकारस्य लोपः भवति भू इति आदेशः भवति तर्हि भूमन् इति भवति भूमन् भूमन् इत्यस्य प्रथम एकवचनं भूमा इति भूमा भूमानौ भूमानः इति सिद्धरूपं भवति भूमा भूमानौ भूमानः इति सिद्धरूपं भवति एवमेवं तत्र इयसुन् प्रत्ययः भवति इति चिन्तयतु इयसुन् इयसुन् प्रत्ययः भवति चेत् बहु इयस् भू इयस् ईकारस्य लोपः भूयस् भूयस् इति शब्दः भवति भूयस् शब्दः भवति भूयस् शब्दस्य प्रथम एकवचने भूयान् भूयांसौ भूयांसः इति सिद्धरूपं भवति भूयान् एते सर्वे शब्दाः प्रसिद्धाः सुपरिचिताः शब्दाः भूयांसः इत्यादि शब्दाः इष्टस्य इट् च इति अग्रिमं सूत्रम् इष्टस्य इट् च इष्टस्य इट् च षष्ठाध्यायस्य पुनरपि प्रासङ्गिकं सूत्रं षष्ठाध्यायस्य चतुर्थपादस्य 159 तत्र बहोः भूच बहोः इति अनुवर्तते भस्य अङ्कस्य इति अधिकारः इदानीम् उपरितनसूत्रे बहोः परस्य इमनिच् इयसुन् विषये उक्तम् अस्मिन् सूत्रे केवलम् इष्ठन् प्रत्ययस्य विषये वदति बहोः परस्य इष्ठस्य लोपः स्यात् समानम् इकारस्य लोपः भवति अत्र विशेषः नाम तत्र इड आगमश्च भवति इट् इति आगमः भवति इट् मध्ये इ इति इट् आगमः भवति इट् आगमे य इति अवशिष्यते इट् मध्ये टकारः इत् भवति इकारः उच्चारणार्थः अवशिष्यते य टित् अस्ति आद्यन्तौ टकितौ आदौ भवति कस्य विहितमस्ति इष्टस्य लोपः इडागमश्च इष्टप्रत्ययस्य इडागमः तर्हि तस्य पूर्वं भवति बहोः इत्यस्य भू इति आदेशः तु भवत्येव तदनुवृत्तिः अस्ति तर्हि बहुशब्दात् परस्य इष्ठन् प्रत्ययस्य इट् आगमः भवति बहुशब्दस्य भू आदेशः भवति इष्ठन् प्रत्ययस्य इकारस्य न इकारलोपः नास्ति बहोः परस्य इष्टस्य लोपः स्यात् लोपः अस्ति एकनिमेषः बहोः परस्य इष्टस्य लोपः भवति अस्तु
टकारः इत् भवति, टकारस्य इत् भवति, टित्वात् प्रत्ययस्य अद्यावयवः। अस्तु, तत्र बहोः भूर्भावस्तु पूर्वसूत्रेण सिद्धः। अस्तु, इष्टस्य आदिलोपः भवति। तर्हि किं भवति एकवारं पश्यामः। बहु इति शब्दः, अर्थः तु समानः, अतिशयेन बहु इत्यर्थे। बहुशब्दात् इष्ट, बहुशब्दस्य स्थाने भू इति आदेशः। भू इट्टागमः भू इ, इष्ट इकारस्य लोपः भूयिष्ठः इति रूपं भवति। वस्तुतः अत्र कश्चन नियमः अस्ति, किञ्चित् द्रव्यमस्ति। अत्र विवरणग्रन्थं तत्र दत्तमस्ति। पश्यतु, बहुशब्दस्य स्थाने भू आदेशः, इकारस्य लोपः, एतद्द्वयमपि पूर्वसूत्रेण तु कृतमस्ति, जातमस्ति। बहुशब्दस्य भू आदेशः, ईकारस्य लोपः, इष्ठन ईयसुन्न इत्यादि। पुनः केवलं इट् आगमः एव अत्र विशिष्टम् अस्ति। एतेन सूत्रेण वस्तुतः विशेषतया किं भवति, एतेन सूत्रेण पूर्वसूत्रे नास्ति इति इट् आगम विधिः। अन्य सर्वं पूर्वसूत्रेण अस्ति। बहोः भू आदेशः पूर्वसूत्रेण अस्ति। इष्टादिषु प्रत्ययानाम् इकारस्य लोपः अपि पूर्वसूत्रे प्रतिपादितमस्ति। विशिष्टं नाम किमस्ति अत्र? विशिष्टं नाम इट् आगमः। तर्हि केवलम् इट् आगमेन भूयिष्ठः इति रूपं भवति। यदा कथं भवति इट् आगमेन भूयिष्ठः इति रूपं भवति इट् आगमेन? तर्हि अत्र लोपः इत्यस्य अनुवृत्तेः आवश्यकता नास्ति वस्तुतः, परन्तु लोपः इति अनुवर्तते। तर्हि तत्र यदि लोपः तत्र भवति तर्हि तत्र इ इति तत्र तिष्ठति एव पुनः, अर्थात् इट् आगमस्य इ इति तिष्ठति एव, अन्यथा तथा रूपसिद्धिः न भवति। कथमिति अहं वदामि। पश्यतु, भू इति भवति। भू इति भवति चेत् इष्ठन् प्रत्ययः भवति। यदि इट् आगमः क्रियते, इट् आगमः क्रियते चेत् तत्र इकारस्य उच्चारणार्थत्वेन लोपः क्रियते, तर्हि भूय अनन्तरं पुनः ष्ठा इत्येव अवशिष्यते। तर्हि भूयिष्ठ इति रूपं न भवति, भूयिष्ठ इति रूपं न भवति। तेन कारणेन तत् लोपानुवृत्ति ज्ञापयति, तत्र इकारस्य लोपः, इट् आगमस्य इकारस्य लोपः न भवति। तर्हि भूयिष्ठ इति भवति, अन्यथा रूपं न प्राप्नोति। अन्यथा भवन्तः यदि इट् आगमे इकारस्य लोपः अपि क्रियते, अनन्तरं पुनः प्रत्ययस्य इकारस्य लोपः अपि क्रियते, तर्हि भूयिष्ठ इति रूपसिद्धिः न भवति। इति एकः पक्षः। अन्यथा तत्र लोपस्य अनुवृत्तिं वयं न कुर्मः चेदपि भवति। लोपस्य अनुवृत्तिं न कुर्मः, इष्ठनित्यस्य इकारस्य लोपानुवृत्तिं न कुर्मः, तर्हि भूयिष्ठ इति रूपं भवति। भू अनन्तरं य अनन्तरम् इष्ठ इति भूयिष्ठ इति रूपं भवति। तर्हि एवं एतयोः एकः मार्गः अवलम्बनीयः इति समस्या अस्ति किञ्चित् तत्र। अर्थात् भवन्तः इट् आगमस्य इकारस्य इत्संज्ञा क्रियते, तर्हि इष्ठन इत्यस्य इकारस्य लोपः न भवति। यदि इष्ठन इत्यस्य इकारस्य लोपः क्रियते, तर्हि इट् इत्यस्य इकारस्य लोपः न भवति। कुत्रचित् एकत्र इकारः अपेक्षितः भवति, तदेव भूयिष्ठः इति रूपं भवति। अन्यथा भूयिष्ठः इति रूपप्राप्तिः न भवति इति अत्र विशेषविषयः अस्ति।
किञ्चित् समस्या अस्ति तत्र। तदेव तत्र वदति बहोः भूर्भावस्तु पूर्वसूत्रेण सिद्धम्। यदि तु लोप इति निवृत्तं तदा यकार आगम इति भाष्यं। तदेव भू इति निवृत्त यदि भू यदि लोप इति निवृत्तं पश्यतु मनोरमायाम् अस्ति तत्र एकनिमेषः। इष्टस्य आदिलोपे कृते इट आगमः। पश्यतु अत्र एवं विवरणम् अस्ति। इष्टस्य आदिलोपे कृते इट आगमः ट इत् भवति, केवलं ट इत् भवति। टित्वाद् प्रत्ययस्य आद्यावयवः तत् स्पष्टम्। अर्थात् इष्टस्य आदिलोपे कृते, इष्टस्य आदिलोपे कृते इत्युक्ते ईकारस्य लोपे इष्टं प्रत्ययस्य आदिलोपे कृते इट् आगमः भवति। तत्र केवलं टकारः इत् भवति, इ इति अवशिष्यते। इति एकः पक्षः। अपरं तु बहोः भूर्भावस्तु पूर्वसूत्रेण सिद्ध एव। यदि तु लोप इति निवृत्तं तदा यकारागमः स्यात् इति भाष्यम्। यदि लोप इति निवृत्तम् अर्थात् ईकारस्य इष्टनित्यस्य ईकारस्य लोपः न भवति तर्हि यकारः इति आगमः भवति, यकारः आगमः भवति, य भवति आगमः इति पक्षद्वयम्। एकं तु इष्टनित्यत्र ईकारस्य लोपः भवति चेत् अत्र इ भवति। यदि इष्टनित्यत्र ईकारस्य लोपः निवृत्तते नास्ति तर्हि अत्र य भवति। कुत्रचित् एकत्र इकारः भवति। एकं तु इट् इत्यत्र इकारः भवेत्, अन्यथा इष्टनित्यस्य इकारः भवेत्। उभयं न भवति, एकमेव भवति। यदि भवन्तः इष्टनित्यस्य इकारं स्थापयति अत्र य, यदि अत्र इ इति स्थापयति तत्र इकारस्य लोपः भवति इति करणीयम् इति तत्र विशिष्टता अस्ति। अग्रे युवाल्पयोः कन् अन्यतरस्याम् इति अग्रिमं सूत्रम्। युवाल्पयोः कन् आदेशः स्यात् इत्यर्थः। कदा? तत्र अनुवृत्ति अस्ति अजादि अनुवृत्ति, अनन्तरं तद्धिताः। अजादि इत्युक्ते वयं जानीमः, अजादि इत्युक्ते इष्ट इयसु इमनिच् इति अजादि प्रत्ययः। तेषु परेषु युव अल्पयोः कन् इति आदेशः भवति। युव इत्यस्य स्थाने अल्प इत्यस्य स्थाने च कन् इति आदेशः भवति। कन् एतयोः इत्युक्ते युवाल्पयोः, युवशब्दः अल्पशब्दः, एतयोः द्वयोः स्थाने कन् आदेशः स्यात् विकल्पेन इष्टेयसोः। स्पष्टमस्ति, तत्र किमपि विशिष्टं नास्ति, पूर्वं यथा अभवत् तदेव। अयम् अनयोः अतिशयेन युवा, अयम् अनयोः अतिशयेन अल्पः इति अर्थद्वयम्। अयम् अनयोः अतिशयेन युवा अथवा अयम् अनयोः अतिशयेन अल्पः इत्यर्थे युवा शब्दः युवन्, युवन् शब्दः, युवन् शब्दात् इष्ठन् प्रत्ययः, युवन् इत्यस्य स्थाने अनेन सूत्रेण कन् आदेशः। भवन्तः रूपं जानन्ति, कनिष्ठः, कनिष्ठः, कनीयान् इत्यादि रूपाणि भवन्ति। कनिष्ठः, कनीयान्। तर्हि युवन् शब्दात् कन् वैकल्पिकं रूपमस्ति यत्, कारणं युवन् शब्दात् वयं पूर्वमपि तत्र एकम् आदेशं कृतवन्तः। यव युवन् शब्दस्य पूर्वसूत्रेपि आगतमस्ति खलु। वन् इति भागस्य लोपः भवति, यु इत्यस्य गुणः भवति। यविष्ठः इति रूपं तु अस्माभिः कृतं पूर्वं, यविष्ठः इति।
तत्र पूर्वसूत्रे यविष्ठः इति पूर्वसूत्रे कृतं प्रिय स्थिर स्फिरो इति सूत्रेण तत्र यविष्ठः इति रूपं तु कृतमस्ति तेन अत्र वैकल्पिकमस्ति तर्हि अतिशयेन युवा अल्पः इत्यर्थे कनियान् इति रूपं भवति कनिष्ठः कनियान् कन आदेशः इष्ठ प्रत्ययः भवति चेत् कनिष्ठ प्रथमा एकवचने कनिष्ठः इयसुन् प्रत्ययः भवति चेत् कन इयस् कनियस् प्रथमा एकवचने कनियान् कनियान् कनियांसो कनियांसः इति सिद्धरूपं भवति पक्षे पक्षे यविष्ठः अल्पिष्ठः इत्यादि रूपाणि भवन्ति पक्षे यविष्ठः भवति कारण युवन् शब्दस्य अल्पशब्दात् अल्पिष्ठः इति रूपम् अतिशयेन अल्पः अल्पिष्ठः विन्मतोर्लुक् इति अग्रिमं सूत्रम् विन्मतोर्लुक् प्रातिपदिकभागस्य विन् इत्यस्य अनन्तरं मतुप् प्रत्ययस्य च लुक् स्यात् इष्टमेसोः इति सूत्रार्थः विन्मतोः इति विन् इति प्रत्ययः यत्र भवति तत् प्रातिपदिके कुत्रचित् विन् प्रत्ययः भवति यदा तत्र स्रग्विन् इति रूपमस्ति स्रग्विन् इति प्रातिपदिकं भवति स्रग्वी स्रग्विनौ स्रग्विनः इति तत्र सिद्धरूपमस्ति स्रग्वी इति शब्दः स्रग्वी इति शब्दः स्रग्विन् इति प्रातिपदिकं तद्विन् प्रत्ययान्तः अस्ति विन् तस्य विन् प्रत्ययस्य लुक् लोपः भवति त्वग्वान् इति शब्दः दत्तः त्वग्वान् मतु प्रत्ययान्त शब्दः तस्य मतु प्रत्ययस्यापि लोपः भवति कदा लुक् लोपः भवति कदा इष्टमेयसोः इष्टयसोः इष्टन् प्रत्ययः परे भवति चेत् इयसुन् प्रत्ययः परे भवति चेत् तत्र प्रातिपदिकस्य किं विन् इत्यस्य विन् इति प्रत्ययस्य प्रातिपदिके वर्तमानस्य मतुप् प्रत्ययस्य च लुक् लोपः स्यात् इत्यर्थः इष्ठन् इमनिच् इयसु अजादि इति अस्ति खलु अत्रापि अजादि अस्ति तेन इष्ठन् इयस् परवर्ती भवति चेत् विन् इति मतु इति प्रत्ययोः लुक् लोपः भवति इति अर्थः अतिशयेन स्रग्वी इति अनयोः अतिशयेन स्रग्वी स्रग्वी इत्युक्ते यस्य हस्ते माला अधिकमस्ति स्रक् इति माला स्रक् इति शब्दस्य माला इत्यर्थः स्रग्वी इत्युक्ते यस्य हस्ते अधिकं स्रक् अस्ति माला अस्ति सः स्रग्वी अनयोः अतिशयेन स्रग्वी द्वयोर्मध्ये अत्यधिकं मालाः सन्ति इत्यर्थे इयसुन् प्रत्ययः तर्हि स्रग्विन् प्रथमं कः अस्ति प्रथमं तु स्रजिष्ठः अस्ति अस्तु स्रजिष्ठः इति पश्यामः स्रजिष्ठः स्रग्विन् इष्ठन् स्रग्विन् इष्ठन् स्रग्विन् इष्ठन् इत्यत्र विन् इत्यस्य लुक् लोपः भवति विन् गच्छति चेत् तत्रत्य गकारः अपि गच्छति तेन जकारः भवति स्रज मूलशब्दः स्रज अस्ति विन् भवति इति कृत्वा तत्र कुत्वो भूत्वा स्रग् इति भवति वस्तुतः मूलशब्दः स्रज अस्ति विन् गच्छति चेत् निमित्ताभाये नैमित्तिकस्यापि अपायः निमित्ताभाये नैमित्तिकस्यापि अपायः इति कृत्वा गकारः अपि निर्गच्छति तस्य स्थाने ज स्रज स्रज इष्ठ स्रजिष्ठ
स्रज इष्ठ स्रजिष्ठ इति रूपम्। स्रजीयान् एवमेवं भवति। स्रज इयस् स्रजियस् विन् प्रत्ययस्य लोपः भवति चेत् स्रज इयस् स्रजियस् तत्र स्रजियस् इति प्रातिपदिकं प्रथमा एकवचने स्रजीयान् स्रजीयान्। अनयोः अतिशयेन स्रग्वीति द्वयोः विषये अस्ति तत्। अनयोः अतिशयेन स्रग्वी इत्यर्थे स्रजियान्। अतिशयेन त्वग्वान् मधुप् मधुप् इत्यस्य उदाहरणं त्वग्वान्। अयम् अनयोः अतिशयेन त्वग्वान् यस्य त्वक् उत्तममस्ति इत्यर्थे अयम् अनयोः अतिशयेन त्वग्वान् इति त्वग्वत् इति मूलशब्दः। त्वग्वत् त्वग्वत् इष्ठ त्वग्वत् इष्ठ। वत् मतुप् प्रत्ययः तस्य लोपः भवति तेन सह गकारोऽपि गच्छति तर्हि त्वच इति भवति। मूलशब्दः त्वच भवति त्वच कारण मतुप् भवति चेत् चकारस्य स्थाने पुनः कुत्वं भूत्वा तत्सर्वं भूत्वा त्वग्वान् इति रूपं भवति। परन्तु निमित्ताभाये अत्रापि नैमित्तिकस्यापि अभायः। तेन कारणेन तत्र मतुप् मतुपः लुक्लोपः भवति चेत् त्वच इति भवति। त्वच इष्ठ त्वचिष्ठ। त्वच ईयसुन् त्वच ईयस् त्वचीयस् तस्य प्रथमा एकवचने त्वचीयान् इति रूपं भवति। त्वचिष्ठः त्वचीयान् इति रूपम्। प्रशंसायां रूपप् इति अग्रिमं सूत्रम्। प्रशंसायां रूपप् सुबन्धात् तिङन्तात् च उभयतापि भवति विशेषनियमः। सुबन्धशब्देभ्यः अपि रूपप् भवति तिङन्तशब्देभ्यः अपि रूपं भवति। प्रशंसा विशिष्ट अर्थे वर्तमानात् प्रातिपदिकात् तिङन्तात् च। तेन कारणेन तिङश्च इति सूत्रस्य अनुवृत्तिः अस्ति अत्र। तिङश्च इति अनुवर्तते तिङः इति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकप्रत्ययः परश्च इति सर्वं यथा पूर्वं भवति। प्रशंसा विशिष्टे स्वार्थे वर्तमानात् तिङन्तात् सुबन्तात् च रूपम् इति फलितम् इति सूत्रार्थः पश्यतु। अत्र अस्ति प्रशंसा विशिष्टे स्वार्थे वर्तमानात् तिङन्तात् सुबन्तात् रूपप् इति प्रत्ययः भवति। रूपप् इति सूत्रार्थः। यदा प्रशस्तः पटुः पटुरूपः इति रूपम्। प्रशस्तः पटुः इत्युक्ते बहुत अच्छा निपुण है एतस्मिन् अर्थे प्रशस्तः पटुः इत्यर्थे पटुशब्दात् रूपप्रत्ययः पकारस्य लोपः पकारः इत्यस्ति रूप इति अवशिष्यते। प्रशस्तः पटुः इत्यर्थे पटुशब्दात् रूप पटुरूपः। प्रशस्तं पचति अच्छा पकाता है। प्रशस्तं पचति इत्यर्थे किं भवति पचति रूपम् इति रूपं भवति। पचति रूपम् इति रूपम्। तत्र तिङन्तस्य उदाहरणं तत् पचति इति तिङन्तं पचति इति तिङन्तं भवति। तिङन्तस्य उदाहरणमस्ति पचति रूपम् इति। कारण तत्र उभयमपि अस्ति सुबन्तादपि भवति तिङन्तादपि भवति इति उक्तं। तर्हि सुबन्तात् भवति चेत् पटुरूपः तिङन्तात् भवति इत्यस्य उदाहरणं पटुरूपम् इति अस्ति।
तिङन्तात् पचति रूपम् इति अस्ति। ईषदसमाप्तौ कल्पपदेशदेशीयरः कल्पपदेशदेशीयर इति प्रत्ययत्रयं विधीयते अत्र। कल्पप देश्य देशीयर इति प्रत्ययत्रयं कस्मिन् अर्थे? ईषदसमाप्तौ ईषदूनः इत्यर्थे। ईषदसमाप्तौ ईषदसमाप्तौ इत्युक्ते तत्र पश्यतु, ईषदसमाप्तिविशिष्टे अर्थे विद्यमान सुबन्धाद् स्वार्थे कल्पपदेश्य देशीयर एते प्रत्ययः भवन्ति। किञ्चित् न्यूनम् इति दर्शयतु। ईषदूनः इति ईषदसमाप्तौ, ईषत् असमाप्तौ इति इत्यर्थे। अर्थात् थोड़ा सा असमाप्तः है, अर्थात् पूर्ण नास्ति, पूर्ण नास्ति, किञ्चित् न्यूनमस्ति इत्यर्थे वर्तमानात् प्रातिपदिकात् एवं तिङन्तात्, तिङः इत्यपि अनुवृत्तिः अस्ति अत्र। तिङन्तात् तद्धिताः ज्ञाप्रातिपदिकात् इति सर्वं भवति। तर्हि पश्यतु, ईषदूनः विद्वान्, पूर्णरूपेण विद्वान् नास्ति, किञ्चित् न्यूनता अस्ति। ईषदूनः विद्वान् इत्यर्थे विद्वत्कल्पः इति प्रयोगः। विद्वत्कल्पः तत्र विद्वस् इति शब्दः, विद्वस् इति शब्दः, कल्प इति प्रत्ययः। तत्र विद्वस् सकारस्य स्थाने तत्र दकारादेशः भवति। वसु स्रंसु ध्वंसु अनुडुहां दः इति एकं सूत्रमस्ति। वसु स्रंसु ध्वंसु अनुडुहां दः इति सूत्रेण विद्वस् इत्यस्य स्थाने दकारः भवति सकारस्य स्थाने। तदनन्तरं दकारस्य पुनः चर्त्वं भवति। तर्हि विद्वत्कल्पः इति रूपं भवति। मूलतः विद्वस् कल्प, सकारस्य दकारादेशः, विद्वत् कल्प, दकारस्य पुनः चर्त्वे तकारे विद्वत्कल्पः इति रूपं भवति। विद्वत्कल्पः भवति। देशप्रत्ययः भवति चेत् विद्वद्देश्यः इति भवति। देशीयर प्रत्ययः भवति चेत् विद्वद्देशीयः इति भवति। त्रयाणामपि एवमेव उदाहरणानि। विद्वत्कल्पः, विद्वद्देश्यः, विद्वद्देशीयः। तिङन्तस्य उदाहरणमस्ति पचति कल्पम्। पचति कल्पम्, पचति कल्पम् इत्युक्ते ईषदूना पाकक्रिया। ईषत् ऊना पाकक्रिया इत्यर्थे पचति कल्पम् इति प्रयोगः। पचति इति तिङन्तात् कल्प। यशस्कल्पम् इति अस्ति तत्र। यशस्कल्पम् किमस्ति? यशस्कल्पम्, यशस् इति शब्दः। ईषदूनं यशः, यशः अल्पं न्यूनमस्ति। ईषदूनं यशः इत्यर्थे यशस्कल्पम् इति रूपम्। ईषदूनं यजुः, कुछ कम यजुर्वेद। ईषदूनं यजुः इत्यर्थे यजुष्कल्पम्। अन्यदपि भवति, यशस्देशः, यशस्देशीयरः इत्यादि इत्यादि रूपाणि भवन्ति। अस्तु, यशस्कल्प इति ईषदसमाप्तौ कल्पदेश्यदेशीयरः।